श्रीविष्णुशतनामस्तोत्रम् वासुदेवं शिशिकेशं वामनं जलसायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं जंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनम् गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरम् वेत्तारं यज्ञपुरुषं यगन यज्ञेशं यज्ञवाहकम् यगन चक्रपाणिं गदापाणिम् शङ्कपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवासनम् त्रिविक्रमं त्रिकालग्नं त्रिमूर्तिं नन्दिकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं शीशं मङ्गलं मङ्गलायुधम् दामोदरं दयोपेतं केशवं केशिसूदनं परेण्यं वरदं विष्णुम् आनन्दं वसुदेवजम् हिरण्यरेतसंदीप्तं पुराणं पुरुषोत्तमम् सकलनिष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशम् सूर्यायुतसमप्रभम् मेघश्यामं चतुर्बाहु कुशलं कमलेक्षणम् ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितम् सर्वज्ञं सर्वरूपस्थवम् सर्वेशं सर्वतोमुखम् ज्ञानं कूटस्थमचलम् ज्ञानपदं परमं प्रभुम् योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयम् प्रभुम् इति नाम शतं दिव्यम् वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वम् सर्वपापप्रणाशनम् यः पठेत् प्रातरुत्थाय वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुशतनामस्तोत्रं सम्पूर्णम् सर्वं श्रीकृष्णार्पणमस्तु